ॐ आसत्येन रजसा वर्तमानान्वेषयन्नमृतं मर्त्यं च हिरण्ययेन सवितारथेन देवो याति भुवना विपश्यन्। अग्निन्दोदं वृणेमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतम्। एषामेषे पशुपतिः पशूनां चतुष्पदामृतिर्दिवतां निष्क्रीतो यज्ञियं भागमेतुराजस्पोषा यजमानस्य सन्तु। अधिदेवता प्रत्यधिदेवता सहिताय भगवते आदित्याय नमः। अग्निर्मूर्धादिवः पृथिव्या अजम् अपागं रेतागं सिजिन्वति स्याना पृथिवी निवेशिनी यच्छा नः शर्म सप्रथाः। क्षेत्रस्य पथिना वयगं हितेनेव यजामसि गामश्वं पोषयित्वारुणा मृडादीदृशे। अधिदेवता प्रत्यधिदेवता सहिताय भगवते अङ्गारकाय नमः। प्रवः शुक्राय भानवे बर्धं हव्यं मतिं च अग्निके सुपोतं यो दैव्यानि मानुषा जनागश्यन्तर्विश्वानि विद्मना जिगाति। इन्द्राणीमासिनारुषु पत्नीमहमश्रवं निह्यस्या अपरं जनजरसा मरदे पतिः। इन्द्रं वा विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः। अधिदेवता प्रत्यधिदेवता सहिताय भगवते शुक्राय नमः। आप्यायस समेतिते विश्वतः सोमवृष्णियं भवावाजस्य सङ्गथे। अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेटजा अग्निं च विश्वशम्भवमापश्च विश्वभेटजीः। गौरीमिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बुभोविषी सहस्रा अक्षरा परमे व्योमन्। अधिदेवता प्रत्यधिदेवता सहिताय भगवते सोमाय नमः। उद्बुध्यस्वाग्ने प्रतिजागृह्येण मिष्टापोऽर्थे सकं सृजेथामकिञ्च पुनः गन्वग्गस्तापितरिङ्गिवानमन्वाथागंसीत्वगितन्तमेतम्। इदं विष्णुर्विचक्रमे त्रेधानिदधे पदं सुमूढमस्य भागं सुरे। विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोऽस्न्यप्त्रे स्थो विष्णोऽस्योरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा। अधिदेवता प्रत्यधिदेवता सहिताय भगवते बुधाय नमः। बृहस्पते अधिगतर्य अर्ह द्विमद्विभाति कृतमज्जनेषु यद्येति तस्मात् द्रविणं धेहि चित्रम्। इन्द्रमरुत्वेह पाहि सोमं यथा शार्याते अपि वस्तस्य तव प्रणीति तपशोरशर्मन्नाविवासन्तकपिकस्य यज्ञाः। ब्रह्मजिज्ञानं प्रथमं परस्ताद्विसीमतः सुरुजोपेन आवह स्वबुद्धियावपमा अस्य विष्ठाः सदश्च ज्ञानिमसदश्च विवः। अधिदेवता प्रत्यधिदेवता सहिताय भगवते बृहस्पतये नमः। षण्णो देवीर्भिष्टिक आपो भवन्तु वीतिगे शिंयोरभिश्रवन्तनः प्रजापतेन त्वतेतान्युन्या विश्वा जातानि परिता बभूव। यत्कामास्ते च हमस्तन्ना अस्तवयज्ञस्यामवदगारकी।